So let us begin. Please sit in any comfortable meditative posture with your hands on your knees in Dhyan or Chin Mudra. Head, neck, shoulders, back all in a straight line. Eyes and mouth gently closed. Become aware of the whole body from the top of your head to your toes. Awareness of the head, neck, shoulders, arms, chest, upper back, abdomen, lower back, hips, both the legs, the whole body. Shift your awareness to your breath, natural, spontaneous breathing coupled with awareness. I am breathing in, I am breathing out, and I am aware I am breathing in, and I am aware I am breathing out. Let this be the form of awareness for a few moments. Shift your awareness to your eyebrow center, Bhumadhya. And at the Bhumadhya, visualize the form of the Mangalamurti, Sri Ganesha. Feel his presence, his grace, his benevolence. And maintaining your awareness on this experience, we shall chant the mantra Om 3 times, followed by the Shanti mantras. Taking in a deep breath. Together. Om Sahana Vavatu Sahanau Bhunaktu Sahaviryam Karavavahai Tejasvinavadhitamastu Ma Vidvishavahai. Om Shanti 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 Harihi Om. Hari Om Tat Sat. Bring your awareness back to the eyebrow center. Keep the awareness of Sri Ganesha. And then gently bring your palms together, rub them against each other, generate some warmth. Place the palms on the closed eyes. Experience the warmth radiating from the palms to your eyes, relaxing and energizing the eyes, the brain, the whole body. And then, when comfortable, gently move the palms away, open your eyes. Hari Om Tat Sat. Namo Narayan. Jai Ho. Today is a very auspicious day. Today is the Janma Day, Janma Din of Param Guru Swami Shivananji Maharaj. He was born on 8th September. And
It is due to his grace that we are able to know about these subjects and these topics, because it is he who initiated Swamiji in the secrets of yoga. And from Swamiji and Swami Niranjananandji and Swami Satyasanganandji, we have been able to receive this knowledge. So today is the day when, in addition to Shri Ganesha, we pay special obeisance to Swami Shivanandji Maharaj and the Guru Parampara. Swami Shivanandji was a giant personality, both physically as well as spiritually. He was a doctor, and after completing his medicine, offering seva for quite some time, then incidents took place in his life which propelled him towards spiritual path. And there he brought about a revolution. He revolutionized the approach to spirituality. So today, in addition to worshipping Ganesha, we will also be offering Shraddha to Swami Shivanandji Maharaj. The Sankalpa which we have taken is the Mahasankalpa of the Aradhana. Sarve api sukhinas santu, sarve santu niramaya, sarve bhadrani pashyantu, ma kaschit dukkha bhag bhave. And joining in this Sankalpa is the Sankalpa for this session. Let us begin with that Sankalpa. For those who have joined in new, in this Sankalpa, there are few places where you need to individually have your personal details chanted. I have put that in the red font. So when we come to that place, then I will pause and you will do the chanting. You will take the details as mentioned. And then the rest of the times, the black bold font is what we will chant together. Let us begin. Om Vishnur Vishnur Vishnuhu Tithir Vishnu Tathavaro Nakshatram Vishnureva cha Yogascha Karanam Chaiva Sarvam Vishnumayam Jagata. I, located at situated near in the Roman year 2022, as a part of the continued collective Satyam Ganesh Aradhana, resolve to chant 11 repetitions of the Ganapati Atharva Shirsha in this session, beginning with the Sadguru Vandana, Sankatanashana Ganesha Stotra, and Ganesh Dhyan. Om Shanti Shanti Shanti. Close your eyes gently and allow the import of the Sankalpa to sink deep within yourself. For success in our endeavors, we need the blessings of the Gurus and benevolence of the Vignaharta, Shri Ganesha.
and we will be invoking them through the Sadguru Vandana and Sankatanashana Ganesha Stotra. Let us begin with the Sadguru Vandana. Shri Ram Jaya Ram Jaya Jaya Ram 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 Bhavasagar Tarana Karana He Ravi Nandana Pandana Khandana He Charanagata Kinkara Bhitamane Gurudeva Daya Kar Dina Jane Hridhi Kandara Tamas Bhaskara He Tuma Vishnu Prajapati Shankara He Parabrahma Parat Paraveda Bane Gurudeva Daya Kar Dina Jane मनवारण कारण अंकुश है नरत्राण करे हरि चाक्षुष है गुणगान परायण देवगणे गुरुदेव दया कर दीन जने कुल कुंडलिनी तुम भंजक है हृदि ग्रंथि विदारण कारण है महिमा तव गोचर शुद्ध मने गुरुदेव दया कर दीन जने अभिमान प्रभाव विमर्दक है अति दीन जने तुम रक्षक है मन कंपित वंचित भक्ति धने गुरुदेव दया कर दीन जने रिपुसूदन मंगल नायक है सुख शांति वराभयदायक है त्रयताप हरे तव नाम गुणे गुरुदेव दया कर दीन जने तव नाम सदा सुख साधक है पतिता धम मानव पावक है मम मानस चंचल रात्रि दिने गुरुदेव दया कर दीन जने जय सद्गुरु ईश्वर प्रापक है भवरोग विकार विनाशक है मन लीन रहे तव श्री चरणे गुरुदेव दया कर दीन जने श्री राम जय जय राम श्री राम जय जय राम
Shri Ram Jaya Ram, Jaya Jaya Ram. Shri Ram Jaya Ram, Jaya Jaya Ram, Jaya Jaya Ram, Jaya Jaya Ram. Closing your eyes for a few moments, offer prayers and pranam to Guru, to Swami Shivananda, to the Guru Tattva. And now we shall seek the blessings of the Vignaharta Shri Ganesh with the Sankata Nashana Ganesha Stotra. Pranamya Shirasa Devam Gauriputram Vinayakam Bhaktavasam Smare Nityam Ayuh Kamartha Siddhaye Prathamam Vakratundam Cha Ekadantam Dvitiyakam Trutiyam Krishna Pingaksham Gajavaktram Chaturthakam Lambodaram Panchamam Cha Shashtham Vikatameva Cha सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ. Now let us meditate on the form of Sri Ganesha. We shall do this with the Dhyana mantra, after which we shall chant the Atharva Shirsha dedicated to Sri Ganesha. Dhyana. Om Kharvam Sthulatanum Gajendra Vadanam Lambodaram Sundaram Prasyandan Madagandhalubdha Madhupa Vyalola Gandasthalam Dantaghata Vidaritari Rudhiraihi Sindura Shobhakaram Vande Shailasutasutam Ganapatim Siddhipradam Kamadam. Om. Meditating upon this form, we shall proceed to the chanting of the Atharva Shirsha. We shall begin with the Shanti mantras. Following that, we shall chant verse 1 to verse 10 11 times. After that, we shall chant the Falashruti verse 11 to 14 once. Shri Ganesha Tharva Shirsham Om Bhadram Karnebhih Shrunuyama Devaha Bhadram Pashyemakshabhiryajatraha Sthirairangaistुष्टुवांसस्तनुभिः व्यशेम देवहितं यतायुः Om Swasti na Indro Vruddhashravaha Swasti na Pusha Vishwavedaha Swasti nastarkshyo Arishtanemihi Swasti no Bruhaspatir Dadhatu Om Shanti Shanti Shantihi Om Namaste Ganapataye Tvameva Pratyakshan Tattvamasi Tvameva Kevalam Kartasi Tvameva Kevalam Dhartasi Tvameva Kevalam Hartasi Tvameva Sarvam Khalvidam Brahmasi Tvam Sakshadatmasi Nityam Rutam Vachmi Satyam Vachmi Avatvam Mam Avavaktaram Avashrotaram Avadataram Avadhataram Avanuchanam Avashishyam Avapashchattat Avapurastat Avuttaratat Avadakshinatat Avachurdhvattat Avadharatat Sarvato Mam Pahi Pahi Samantat
त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरोम् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं कारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्छ्रुतगायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रुदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यातौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमो शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरोम् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्छ्रुतगायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम्
एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सैषा गणेश विद्या गणकऋषिः निच्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं वरदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यातौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम्
बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः नित्युद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अपश्चात्तात् अपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरूपं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्चुरद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः
त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरम् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणकृषिः निचृद्गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं प्रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धां रक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्म भूर्भुवस्वरम् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि
त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं कालदेहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं सगंहिता संधिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं गदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय कदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सैषा गणेश विद्या गणकऋषिः निचृद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं
भक्तानुकंपिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो लातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तु लंबोदरायै दन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमोशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरूम् गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं कृतं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदरायै कदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचा नमो शिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा त्वं ब्रह्मभूर्भुवस्वरूम्
गणादीं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः अर्धेन्दुलसितं कारेण रुद्धम् एतत्तव मनुस्वरूपं दकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निच्छ्रुद्गायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं त्वदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशीर्षंयोधिते स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थ काम मोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनाद् यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिर्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद् भवति य एवं वेद इत्युपनिषत्। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। Hari Om Tat Sat. Gently close your eyes. Hear the mantra vibrations chanting, reverberating in your ears, in your heart, in every bit of your being. For some time, remain aware of the energy generated, which is spreading in the body, in the mind, in the emotions. And while you are aware of this energy, if some thoughts arise, if some emotions arise, if the mind sways to different sense objects, just become aware of the movement of the mind and gently bring the mind back to
the chanting which just took place. If there are thoughts coming up, if there are emotions coming up, keep on observing them. Then gently disengage your mind from the thoughts, from the emotions, from the external stimuli, and connect it to this inner energy which is swirling around. Observe the impact of this chanting at all dimensions. Slowly bring the awareness back to the body. Awareness of the contact points between the body and the floor, contact points between the body and the clothes, body and the breeze. Externalize your awareness a bit and become aware of the sounds and smells coming to you from inside the room. Extend your awareness a bit more and become aware of the sounds, smells, situations, circumstances existing outside the room. Bring the awareness back to the body and gently move the fingers, wiggle the toes, roll the neck slightly from side to side, interlock the fingers, take them above the head, stretch your body. Bring the hands back on the knees and then gently open your eyes. Hari Om, Tat Sat, Namo Narayan, Jai. With this, we complete one aspect of our morning Aradhana dedicated today to Sri Ganesha and to Swami Shivananji Maharaj, whose birthday it is today. And now we shall move ahead to the second part of our morning sadhana, the Swadhyay of the Yoga Sutras of Patanjali. We have been doing this Swadhyay. We are in the 8th week and we will be chanting Sutras 38 to 41. We shall chant them 2 times, after which we will look at the meaning of these sutras. Let us begin. Swapna nidra jnanalambanam va yatha bhimata dhyanadva paramanu paramamahatvantosya vashikaraha क्षीणवृत्तेरभिजातस्येव मणिर्ग्रहितृ ग्रहणग्राह्येषु तत्स्तदञ्जनता समापत्तिः. Once again,
स्वप्न निद्रा ज्ञान आलंबनम वा यथा अभिमत ध्यानात् वा परमाणु परम महत्व अंतः अस्य वशीकारः क्षीण वृत्तेः अभिजातस्य एव मणेः ग्रहितृ ग्रहण ग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः. Let us go to Sutra 41 to understand the meaning of Sutra. This is a very interesting sutra. क्षीण वृत्ते अभिजातस्य एव मणेः ग्रहितृ ग्रहण ग्राह्येषु तत्स्थ तदञ्जनता समापत्तिः. क्षीण वृत्तेः, literally it means that when the vrittis have got weakened. Actually it means a state when the vrittis have almost been eliminated. Abhijatasya, just like a very well polished. Abhijatasya means well polished. Eva, just like. Manehe, a crystal, a well polished crystal. Grahitru, the cognizer, the one who cognates. Grahana, the medium of cognition, that is the senses. Grahyeshu means the object of cognition, which is the sense objects. Tatstha means resting upon. Tadanjanata, takes upon that color. Samapattihi, complete absorption. And samapatti is again a state. So what does this sutra mean? We need to understand this properly. When the chitta attains the state of kshina vritti, means when the vrittis have almost been finished off, eliminated, then there is complete absorption of the mind into the cognizer, the object of cognitions, the sense objects, and the medium of cognitions, the senses, resulting in an untainted, pure, perfect reflection, just like a well-polished crystal which reflects the color of whichsoever object it rests upon. Such a state is known as samapatti. Now, this is a very interesting state, interesting sutra. It tells that by the practices which have been spoken of in the last almost 10 sutras, the state of yogaha chitta vritti nirodhaha, that we have started moving in that direction. Almost nirodh has happened, 60, 70, 80, 90%, depending. When that happens, there is a state which is called as kshina vritti. The vrittis have almost been gone. Only traces, memories of very faint remains are there. Then there is a complete absorption of the mind. There are three things: the cognizer, something which cognates, the object of cognition outside, the sense object, the medium of cognition, the senses. All of them, they come into a very same state, high fidelity. So there is no discrepancy over there. So there's a complete absorption of all of this into one, which results into a complete reflection. Whatever is the mind sits upon, contemplates, exactly that is reflected inside. How? Like a well-polished crystal. You have a diamond. Now, that diamond is a raw diamond.
it does not reflect. Then you just cut the diamond into the proper shape. It reflects a little bit, but there is some different colors which come in. But then you polish it completely. When it is polished fully, it is made perfect. At that time, if you place it on a red object, it will reflect red color. If you put it on a blue object, it will reflect blue color. And it is as if there is nothing in between. That diamond almost does not exist. When such a state is reached, that state is known as samapatti. Such is the states of yoga which have to be eventually reached by sadhaks who are serious in the science of yoga. With this, we complete today's Aradhana and we dedicate it to Swami Shivanandji and to Sri Ganesha. And I'm sure all of us will understand, will know that this is not easy. At least for me, I don't feel it is easy. I won't be able to do all of this. I don't know, maybe some of you could do it. But Swami Shivanandji realized after completing the whole process, he said once that I have reached that place beyond which there is nothing. And after that, then he came back in compassion to the people of the world. And he brought this knowledge to us, like many saints who have done it in the past earlier also. And he realized that it is not easy for people to do this. Maybe 5,000 years ago, the state of mind was different. But today, the state of mind is different. We can't do this. So how can we reach that goal, which we have been reading about? And then in the next week, again, we are going to go into different types of samadhi, which doesn't seem to be likely for us because we can't keep our mind focused for a moment or so. That is why he formulated other path, which is much simpler, but it incorporates the same very principles, keeping in mind the limitations of humankind. That is the yoga which Swami Shivanandji called as the Eightfold Path for today's times. And that is serve, love, give, purify, meditate, realize. And having realized, be good, do good, and be kind, be compassionate. The Eightfold Path. After realization, he says, does not stop. Okay, I have realized, Aham Brahmasmi, job not done. Then come back. Be good, do good, be kind, be compassionate. That is the ultimate. And that is the way we can progress in our life. So it is to such a giant personality that we bow on today's occasion of his birthday. Hari Om Tat Sat. Namo Narayan. Namo Narayan. 3,000 mark. Namo Narayan. Namo Narayan. Yes, Sri Vidyanandji? Crossed 3,000 mark of our chanting. Kya baat hai. What a very nice thing, huh? Bahut, very, very nice. Beautiful. Namo Narayan. Namo Narayan. Do we have Ashish with us here? Namo Narayan, Swamiji, Ashish here. Namo Narayan, Ashish. So there was a request from different people. I'm sure many of you already know what we are doing, but
somebody had requested what is it that what are the different yoga practices and yoga activities that we do as a part of the activities of Satyam Sumiran Yoga Research Foundation. So I will request Ashish, if you could briefly give everybody a small outline of the various yogic yoga related activities. Sure, Samaji, I can do that. Can you give me the privilege to share the screen? I have one single slide that I can present so that Oh, people can beautiful. see. Yeah, done. Okay, so as Samaji said, there are a number of sessions planned for both for the internal SSYRF group as well as open to outside people for different aspects of our wellness here. And Swamiji has kindly taken the time to really help us dive to the deepest extent possible where we can improve different aspects of our wellness. The, the first one that is there in the calendar is the metabolic disorders yoga session. The metabolic disorder is primarily about the different diseases that people can get because of disorders related to metabolism, which is hypertension, diabetes, and stress-related issues. So this workshop is going to be across six or eight different sessions from September, starting from September 12th. The This is open for registration now, so I would strongly advise that people are able to register for this. And it's going to be a very deep dive session where not only the background about the issues will be shared, but also different yoga practices will be actually done by Swamiji, and we could inculcate that in our daily lives and help mitigate the issues that come out from these problems. So this is the metabolic disorder, which is starting very soon. After this, we have the yoga for cancer session, where we would learn more about how to prevent cancer and how to manage it, given that cancer has become an epidemic now, and every other household is getting impacted by it in one way or the other. So this is the session that is starting um, um, from 24th of September. So it will start with a webinar on 24th, and then the workshops will follow after that. This will also be open for registration very soon. The next one would be the yoga for muscles, bones, and immunity. This is probably primarily for general health, where we can take care of our flexibility, strength, and different aspects of the physical body. More very much aligned to what we want to do for our day-to-day wellness. Registration for this will also start very soon. The details of this will start getting published from 24th of September. The actual workshop will start at some time in October. Then we have yoga for stress management and emotional resilience. So this is about the mental wellness aspect of our lives, where how to manage stress and how to become more resilient emotionally would be shared by Swamiji, and how we can become how we can gradually become more able to handle day-to-day situations, which can often lead to different kinds of diseases because of the thought process that we have. So we would learn more about how to manage that. That would be followed by the women's yoga, which is actually going to be an ongoing program. So the others are more like workshops, which will start and end in some time. But women's yoga is going to be an ongoing program, which is, I think, all the women in the group who have privilege to know about this are really looking forward to, and I would strongly advise others also to really register for it. This is going to be 2 days per week in the morning, and this is going to help women become more healthy, and would focus on primarily their wellness. So apologies to the men here, but this is something that will have a registration page, which I would share very soon. So all of these 5 or 6 workshops which are immediately planned are something which would have registration pages, and I would share it to the whole group and publicize it very shortly. There are more workshops being planned as well. These were the immediate ones that we have finalized on, starting very soon, starting with the metabolic disorders.
So this was a very brief on the yoga things that we are planning. Swamiji, anything that you would like to add here? Three things that there is also, you see, these are for therapy for health, and then for spiritual growth and wellness and personal development. We have, like, we are having Chakra Shuddhi part 1 going on. We will be having another session which will help us understand about our role between ourselves and the ecology, the tattvas, and the shuddhi of the tattvas. That is going to be there. There will be also, once we will be finishing the swadhyay of the first chapter of Maharishi Patanjali, we will be starting a swadhyay of a different subject, which will be on Atma Bodh, no, on Tattva Bodh. So, you see, we speak of tattvas. So, both these will be parallel. And then that way, then multiple things will be, these things will be going on over a period of time. And all of you who are interested can join in. And this women's yoga, actually, it was not in our schedule, but by popular demand, it was there. And we said that is also very essential, because they are the backbone of the society. And if there is a popular demand from them, we will need to acknowledge that. So that is the activities on yoga, which are being planned by SSYRF. And other activities are also there. Shilpa, somebody should also introduce what are the other activities, the seva activities, either today or tomorrow. And once again, reminding those people who haven't attended earlier, tomorrow is going to be the Purnahuti. The Purnahuti will take place with Havan, and the Havan will be of the Atharva Shirsha mantras. So I will be sharing with you the mantras, but basically, can you see my screen? I hope so. So suppose here you have the mantra. The mantra starts with Namaste Ganapataye, all the way till the end of one. So this is one mantra. So we will start and say Om Namaste Ganapataye Tvameva Pratyaksha Tattvamasi and all till Sakshad Atma Sinityam. Then we will say Swaha, and we have made one offering. Next we go Om Rutam Vachmi Satyam Vachmi Swaha. Then Om Avatvam Mam Avavaktaram, and so on till Pahi Pahi Samantat Swaha. That way we will be doing the ahutis with the Atharva Shirsha mantras, which we have been chanting for the last 8-9 days. We will be doing 11 rounds, what we have been doing every day. So it is going to be a long thing, but a fitting finale that will happen tomorrow morning, India time. And tomorrow evening, we will be having some interactions about your experiences, your doubts, your questions, your views. That tomorrow evening is the time when you talk and I listen. Okay. So with this, let us conclude today. Keep in mind the memory of Swami Shivanandji and of Sri Ganesha, so that they may bring auspiciousness to your day. And lastly, before we leave, spend some time thinking about the sankalpa which Power off. you take. We have generated a lot of energy during this 8-9 days. How do we want to direct this energy? To which purpose, direction? That is what you should think over. And when Ahuti happens, then mentally you should take that sankalpa. With this, let us conclude. Hari Om Tat Sat. Narayan Jai.